संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में अनिश्चयार्थक चित्त के बारे में हम जानकारी प्राप्त कर रहे थे। इस पाठ में भी उसी का अनुवर्तन करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां हार्दं स्वागतम्। पूर्वतन पाठे वयं ज्ञातवन्तः यत् कुत्र, कति, कदा इत्यादयः प्रश्नार्थकाः शब्दाः तैः सह चित् इत्यस्य योजनेन अनिश्चयार्थकाः भवन्ति इति। यथा तत्र कतिचित् जनाः सन्ति, सः कदाचित् कार्यं करोति, मम स्यूतः कुत्रचित् अस्ति। एतादृशानि बहूनि वाक्यानि वयम् उक्तवन्तः अपि, तथापि इदानीं पुनस्मरणार्थम् आरम्भे भवन्तः कानिचित् वाक्यानि वदन्तु। भवती आरम्भं करोतु। मम पतिः धनं कुत्रचित् स्थापयति। अहं कतिचित् पुस्तकानि पठितवती। समीचीनम्। अहं कदाचित् चलनचित्रं पश्यामि। अहं कदाचित् दिल्लीं गमिष्यामि। छात्रः कुत्रचित् क्रीडति। शिक्षकः कुतश्चित् आगच्छति। अलसः कुत्रचित् निद्रां करोति। अहं कथञ्चित् कार्यं साधयामि। अहं कदाचित् सत्यं वदामि। किं शब्दस्य रूपैः सह अपि चित् योजनेन अनिश्चयार्थकत्वं सिद्ध्यति इत्यपि वयं ज्ञातवन्तः। तद्विषये इदानीं विस्तरेण अभ्यासं कुर्मः। तदर्थं प्रथमं वयं किं शब्दस्य पुल्लिङ्गरूपाणि सकृत् वदामः। अहं प्रथमां पङ्क्तिम् उच्चारयामि, भवन्तः अपि उच्चारयन्तु, अनन्तरम् अन्यानि रूपाणि अपि वदन्तु। कः, कौ, के। कः, कौ, के। कं, कौ, कान्। केन, काभ्यां, कैः। कस्मै, काभ्यां, केभ्यः। कस्मात्, काभ्यां, केभ्यः। कस्य, कयोः, केषां। कस्मिन्, कयोः, केषु। एतेषु एकैकेन रूपेण सह अपि चित् योजनं कर्तुं शक्यते। यथा कः चित् कश्चित्, कौ चित् कौचित्। के चित् वदन्तु। केचित्। एवं रूपाणि भवन्ति। अर्थं वयं जानीमः एव। यथा कः चित् कश्चित्, मार्गे कश्चित् गच्छति। सः कः इति अहं न जानामि, स्पष्टं न जानामि। तादृश सन्दर्भेषु अहं वदामि मार्गे कश्चित् गच्छति, बहुवचने केचित्। एवं वाक्ये प्रयोगः भवति। अन्यासु विभक्तिषु अपि कथं रूपाणि भवन्ति इति इदानीं पश्यामः। कं चित् अनयोः योजनेन कञ्चित् इति रूपं भवति। अस्य लेखनम् एवं करणीयम्। कञ्चित्। बहुवचने कान् चित्, तस्यापि लेखन समये किंचित् परिवर्तनं भवति। कांश्चित् इति वक्तव्यं। वदन्तु। कांश्चित्। एकवारं वदन्तु। कञ्चित्, कांश्चित्। उत्तमम्। तृतीया विभक्तौ केन चित् योजनं योजयन्तु। केनचित्। केनचित्। काभ्याञ्चित्
कैः चित् कैश्चित् वदन्तु अतः तृतीया विभक्तौ एकवचनं बहुवचनं च पुनः वदन्तु चतुर्थी विभक्तौ रूपाणि एवं भवन्ति एतैः सह चित् योजनीयम् कस्मै चित् योजयन्तु काभ्यां चित् समानं केभ्यः चित् केभ्यश्चित् वदन्तु एकवचन रूपं बहुवचन रूपं च वदन्तु एकवचनं बहुवचनं च पुनः वदन्तु उत्तमम् पंचमी विभक्तौ एकवचने कस्मात् चित् अनयोः योजनेन कस्माच्चित् वदन्तु कस्माच्चित् एकवचने बहुवचने केभ्यश्चित् द्विवचने तु काभ्याञ्चित् इति भवति बहुवचने केभ्यश्चित् षष्ठी विभक्तौ चित् योजयित्वा वदन्तु कस्यचित् अन्यत् किमपि परिवर्तनं नास्ति कस्यचित् कयोश्चित् बहुवचने केषां चित् लेखन समये एवं भवति केषाञ्चित् वदन्तु एकवचन रूपं बहुवचन रूपं च पुनः एकवारं वदन्तु उत्तमम् सप्तमी विभक्तौ अपि किञ्चित् परिवर्तनं भवति कस्मिन् चित् योजनेन कस्मिंश्चित् इति रूपं भवति कस्मिंश्चित् वदन्तु कयोश्चित् बहुवचने केषुचित् योजयन्तु केषुचित् इदानीं पुनः एकवचनं बहुवचनं च वदन्तु एवं रूपाणि भवन्ति एतावता सर्वाणि रूपाणि कथं भवन्ति इति वयं ज्ञातवन्तः। अब आप लोगों ने जान लिया कि किम शब्द का पुल्लिंग रूपों के साथ चित् जोड़ने से कैसे रूप बनते हैं। एतेषां प्रयोगः अपि ज्ञातव्यः। पूर्वतन पाठेषु वयं विशेषण विशेष्य भावमपि ज्ञातवन्तः। किं शब्दोऽपि विशेषणं भवति अतः विशेष्यस्य लिंगं वचनम् अनुसृत्य एतेषां रूपाणि अपि प्रयोक्तव्यानि। यथा अहं ग्रन्थं पठितवान् कञ्चित् ग्रन्थं पठितवान् ग्रन्थान् पठितवान् कांश्चित् ग्रन्थान् पठितवान् एतेन क्रमेण वाक्यानां प्रयोगः भवति। इदानीं भवन्तः एतेषां भिन्न भिन्न रूपाणां प्रयोगं कृत्वा कानिचित् वाक्यानि वदन्तु। भवती आरम्भं करोतु। अहं कञ्चित् श्लोकं गायामि। मार्गे कौचित् भिक्षुकौ गच्छतः। कस्मैचित् बालाय पुस्तकं ददामि। गायकः कस्माच्चित् नगरात् आगच्छति। मम पुत्रः कैश्चित् बालकैः सह क्रीडति। अहं केषाञ्चित् छात्राणां नामानि जानामि। मम पतिः काञ्चित् वैद्यान् पश्यन्ति। कांश्चित् वैद्यान् पश्यति। पुनः वदतु। मम पतिः काञ्चित् वैद्यान् पश्यति। उत्तमम्। कश्चित् रजकः कस्मैचित् वस्त्रं ददाति। उत्तमम्। केचित् शिक्षकाः आगच्छति। केचित् शिष्याः आगच्छन्ति। वदतु।
केचित् शिक्षकाः आगच्छन्ति किं शब्दस्य स्त्रीलिङ्गरूपाणि अपि वयं जानीमः एव, तथापि एकवारं वदामः। वदन्तु। कस्याः काव्यां काव्यः कस्याः कयोः कासां कस्यां कयोः कासु। एतैः रूपैः सह अपि चित् इत्यस्य योजनेन अनिश्चयार्थकत्वं सिद्ध्यति। रूपाणि कथं भवन्ति? का चित् योजयन्तु। काश्चित्। पुनः वदन्तु। एवमेव द्वितीया विभक्तौ कां चित् योजनेन काञ्चित्। वदन्तु। काञ्चित्। पुनः भवन्तः एव इदानीं स्वयं रूपाणि वक्तुं शक्नुवन्ति। तृतीया विभक्तौ वदन्तु। काभिश्चित्। उत्तमम्। एवमेव अग्रेपि वदन्तु। पंचमी विभक्तौ कस्याः चित् कस्याश्चित्। वदन्तु। स्वयमेव वक्तुं शक्नुवन्ति। पुनः अग्रे वदामः। एतस्य लेखनसमये एवं भवति। कासाञ्चित्। वदन्तु। सप्तमी विभक्तौ एकवचनं कस्याञ्चित् लिखामि। कस्याञ्चित्। वदन्तु। एवं स्त्रीलिंग रूपाणि अपि वयं सम्यक् ज्ञातवन्तः। एतेषां रूपाणां वाक्येषु प्रयोगः एवं भवति। मार्गे काचित् महिला गच्छति। मम कार्यालये काश्चन पत्रिकाः सन्ति। अहं काश्चन सञ्चिकाः परिशीलयामि। कस्यैचित् बालिकायै पारितोषिकं ददामि। कस्याञ्चित् नगर्यां कश्चन राजा आसीत्। एतादृशवाक्यानि भवन्ति। इदानीं भवन्तः अपि कानिचित् वाक्यानि वदन्तु। काञ्चित् शिक्षिकां पृच्छामि। कासुचित् पत्रिकासु उत्तमानि चित्राणि भवन्ति। काश्चित् शाटिकाः क्रीणामि। कयाचित् महिलया सह जलपानं करोमि। उत्तमम् उत्तमम्। काश्चित् वाटिकासु विहारं करोमि। कासुचित् वाटिकासु। पुनः वदतु। कासुचित् वाटिकासु विहारं करोमि। शिक्षकः काञ्चित् आह्वयति। कस्यैचित् बालिकायै फलं ददाति। पुनः वदतु उच्चैः। कस्यैचित् बालिकायै फलं ददाति। काचित् बालिका तत्र क्रीडन्ति। काश्चित् बालिकाः। काश्चित् बालिकाः तत्र क्रीडन्ति। काभिश्चित् बालिकाभिः सह गच्छामि। अब आपने ये भी जान लिया कि किम शब्द के स्त्रीलिंग रूपों के साथ चित जोड़ने से कैसे रूप बनते हैं। इन रूपों का वाक्यों में प्रयोग कैसे करना है ये भी आपने देखा। नपुंसकलिंगस्य
रूपैः सह अपि चित् योजनेन किञ्चित् किं के कानि इति रूपाणि किञ्चित् केचित् कानिचित् इति रूपाणि भवन्ति। एवमेव चित् इत्यस्य स्थाने चन इत्यस्यापि योजनं कर्तुं शक्यते। अर्थस्तु समानः एव। चित्त के स्थान पर चन का भी उपयोग किया जा सकता है। ये दोनों ही समानार्थी शब्द है। आपद्गतोऽपि महतो महत्त्वं नैव हीयते। आपद्गतोऽपि महतो महत्त्वं नैव हीयते। यथा स्वर्णस्य दग्धेऽपि हानं नैवाप्नुते मूल्यम्। यथा स्वर्णस्य दग्धेऽपि हानं नैवाप्नुते मूल्यम्। आपद्गतोऽपि महतो महत्त्वं नैव हीयते। यथा स्वर्णस्य दग्धेऽपि हानं नैवाप्नुते मूल्यम्। हानं नैवाप्नुते मूल्यम्। अस्मिन्नपि सुभाषिते महापुरुषाणां माहात्म्यं वर्णितम् अस्ति। महापुरुषाः यदा आपदं प्राप्नुवन्ति तदानीमपि तेषां महत्त्वं नापगच्छति इति सुभाषितकारः अभिप्रैति। तस्मिन् विषये सः एकम् उदाहरणम् अपि दर्शयति। सुवर्णं यदा अग्नौ स्थाप्यते तदा तत् दग्धं भवति, कष्टम् अनुभवति। किन्तु तस्यामपि अवस्थायां सुवर्णस्य मूल्यं न्यूनं न भवति। एवमेव कष्टपरिस्थितौ अपि महापुरुषाणां महत्त्वं माहात्म्यं वा सर्वथा न्यूनं न भवति इति तात्पर्यम्। सुभाषित का अर्थ, विपत्ति काल में भी महापुरुषों की महानता क्षीण नहीं होती है। ठीक उसी तरह जिस तरह सोना अग्नि में तपने पर भी उसके मूल्य में किसी प्रकार की क्षति नहीं होती है। किंचन नगरं तत्र कश्चन न्यायाधिकारी आसीत्। सः न्यायवितरणे अत्यन्तं दक्षः आसीत्। तस्य कीर्तिः सर्वत्र प्रसृता आसीत्। कदाचित् तस्य देशस्य महाराजः एतां वार्तां श्रुतवान्। न्यायाधिकारिणं परीक्षितुं सः इष्टवान्। तदर्थं स्वस्य वेषपरिवर्तनं कृत्वा वणिजः वेषं धृत्वा अश्वमारुह्य सः एतत् नगराभिमुखं प्रस्थितवान्। मार्गे सः कञ्चित् भिक्षुकं दृष्टवान्। भिक्षुकः भिक्षां याचितवान्। वणिक् तस्मै एकं नाणकं दत्तवान्। तदा भिक्षुकः उक्तवान्, भोः, भवान् यत् नगरं गच्छति अहमपि तत्र आगन्तुम् इच्छामि, कृपया मां नयतु इति। वणिग्वेषधारी महाराजः अस्तु इति
तमपि अश्वस्य उपरि उपवेश्य अश्वम् अग्रे प्रेरितवान्। तौ तत् नगरं प्राप्तवन्तौ। तत्र गन्तव्यं स्थानं यदा प्राप्तं तदा वणिक् भिक्षुकम् अश्वात् अवतरतु इति उक्तवान्। अहो आश्चर्यं! तदा भिक्षुकः वदति, एषः मम अश्वः, भवानेव अवतरतु इति। तदनन्तरं तयोः मध्ये विवादः जातः। अयं मम अश्वः इति। वणिक् साक्षात् न्यायाधिकारिणः समीपं गतवान्, तं निवेदितवान् च। न्यायाधिकारी सर्वं वृत्तान्तं श्रुतवान्। भटानां द्वारा तं भिक्षुकम् अपि तत्र आनायितवान्। अनन्तरं सः द्वौ अपि आदिष्टवान्, इदानीं गम्यताम्, एषः अश्वः अद्य अत्रैव भवतु। भवन्तौ गत्वा श्वः प्रातःकाले अत्र आगच्छताम्, तदा अहं निर्णयं श्रावयिष्यामि अश्वः कस्य इति। तौ द्वौ अपि ततः गतवन्तौ। अत्रान्तरे न्यायाधिकारी वणिजः अश्वसदृशानेव बहून् अश्वान् आनाय्य न्यायालयस्य प्राङ्गणे स्थापितवान्। अनन्तरदिने यदा द्वौ अपि आगतवन्तौ तदा न्यायाधिकारी प्रथमं भिक्षुकम् उक्तवान्, भवान् तत्र गत्वा स्वीयः अश्वः कः इति अभिजानातु इति। भिक्षुकः दृष्टवान्, बहवः अश्वाः आसन्, तथापि सः तस्य अश्वस्य अभिज्ञानं प्राप्तवान्। एषः एव मम अश्वः इति उक्तवान्। अनन्तरं न्यायाधिकारी वणिजम् आहूय स्वीयम् अश्वम् अभिज्ञातुम् आदिष्टवान्। वणिक् अपि स्वस्य अश्वम् अभिज्ञातवान्। तदनन्तरं सर्वं विचिन्त्य न्यायाधिकारी निर्णयं घोषितवान् यत् अश्वः वणिजः एव, न तु भिक्षुकस्य इति। तद् श्रुत्वा भिक्षुकः लज्जया शिरः अवनमय्य ततः गतवान्। तदा महाराजः स्वस्य वास्तविकं परिचयं वदन् तं न्यायाधिकारिणं पृष्टवान्, भवान् कथं ज्ञातवान् एषः अश्वः मम एव इति। न्यायाधीशः उक्तवान्, वस्तुतः न्यायनिर्णयम् अश्वः एव अकरोत्। अहं यदा भिक्षुकं तस्य अश्वस्य समीपं नीतवान् तदा अश्वः तिरस्कारभावं प्रदर्शितवान्। भवन्तं यदा अश्वस्य समीपं प्रेषितवान् तदा अश्वः भवती स्नेहभावं दर्शितवान्। तद्दृष्ट्वा एव अहं निर्णयं कृतवान् अश्वः कस्य इति। न्यायाधिकारिणः चातुर्यं ज्ञात्वा महाराजः नितरां सन्तुष्टः अभवत्। सः तस्य सम्माननं कृतवान्। कथायाः अर्थः ज्ञातः खलु? धन्यवादः। नमो नमः। इसी के साथ अब ये पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।